सुवर्णां हरिणीं सुवर्णरजतध्वजां हिरण्मयीं लक्ष्मीं जातवेदमावह जातवेदो लक्ष्मीमनपगामिने यस्यां हिरण्यं विन्देयङ्गामस्वं पुरुषानः पूर्वां रथमध्यां हस्तिनाथप्रबोधिने श्रियं देवीमुपपये श्रीर्मा देवीर्जुषताम् स्मितां हिरण्यप्राकार आर्द्रां हरन्तीन्द्रब्धां अर्पयन्ति मे स्थितां पद्मवर्णां तामिह पक्वये श्रियेन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्ट उदारा पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायताक्षी विश्वप्रिये विष्णुमनानुकूले त्वत्पादपद्मं मयि सन्निधत्स्व श्रियै जातश्रिजानिर्याय श्रियं वयोजरितृभ्य दधातु श्रियं वसना अमृतत्वमायन् भवन्ति सद्यः समिधा मिदद्योन श्रिय एवैनं दच्छ्रियामा दधाति सन्ततमृचावषट्कृत्यं सन्धत्तं सन्धीयते प्रजया पशुभिः एवं वेद ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् ओमिद्भूर्णाद्योर्वरिणान्तरिक्षं महित्वा उपस्थे देदेव्यदिदेग्निमन्नादमन्नात्यायादधे आयङ्गौ प्रश्निरक्रमीदसनं मातरं पुनः पितरं च प्रयस्वः जगं श्रद्धामविराजति वाक्पतङ्गायसि श्रिये सद्यस्य वहद्युभिः अस्य प्राणादपानत्यन्तश्चरतिरोचना यक्षन्महिषस्सुवः यत्त्वा क्रुद्धः परो वपमन्युना यदवर्त्या सुकल्पमग्ने तत्तव पुनः दीपयामसि यत्ते मन्युपराप्तस्य पृथिवीमनुदध्वसे आदित्या विश्वे तद्देवावसवश्च समाभरन् मेदिनी देवी वसुन्धरा वसुधा देवी वासवी ब्रह्मवर्चस पितृणा श्रोत्रं चक्षुर्मनः देवी हिरण्यगर्भिणी देवी प्रसूवरी सदने
सत्यायने सीता समुद्रवती सावित्री हना देवी वाक्यगी महोधरणे महोदधिष्ठा शृङ्गे शृङ्गे यज्ञे यज्ञे विभीषणी इंद्रपत्नी व्यापिनी सुरसिज इह वायुमती जलशयने श्रियंधा राजा सत्यन्त परिमेदिनी परिधत्तंगाय कृष्णभद्रे मही देवी माधवी माधवप्रिया लक्ष्मी प्रियसखीं देवीं नमाम्यच्युतवल्लभां धनुर्धरायै विद्महे सर्वसिद्ध्यै च धीमहि तन्नाधराय प्रचोदयात् धनुर्धरायै विद्महे सर्वसिद्ध्यै च धीमहि तन्नाधराय प्रचोदयात् शृण्वन्ति श्रोणाममृतस्य गोपाम् पुण्यमस्यावुपसृणामि वाचम् महीं देवीं विष्णुपत्नीमजूर्या प्रतीचिमेनागं हविषाय जामः वेदा विष्णुरुगाय विचक्रमे महीन्दिवं पृथिवीमन्तरिक्षम् वज्रोणैः श्रव इच्छमाना पुण्यग्श्लोकं यजमानाय कृण्वति गुणाहि कृतवती सवितराधिपत्यै पयस्वतीरन्तिराशानो अस्तु ध्रुवादिशां विष्णुपत्न्यघोरा शेषाना सहसोय मनोता बृहस्पतिर्मातरिस्वोऽथवायुः सन्धुवानवाता अभिनो गृह्णन्तु शम्भो दिवो धरुणपृथिव्या अस्येशाना जगतो विष्णुपत्नी सन्नो मित्रस्य वरुणः तन्नो भवत्वर्यमा सन्न इन्द्रो बृहस्पतिः तन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्देवायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु भक्तारम् ॐ शान्ति शान्ति शान्तिः तन्नो मित्रस्य वरुणः तन्नो भवत्वर्यमा तन्न इन्द्रो बृहस्पतिः तन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मवादिशम् प्रथमवादिशम् सत्यमवादिशम् तन्मामावीत् तद्वक्तारमावीत्
भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः नमो वाचेयाचोदिताय चानुदिता तस्यै वाचे नमो नमो वाचे नमो वाचस्पतये ऋषिभ्यो मन्त्रकृत्यो मन्त्रपदेभ्यो मृषयो मन्त्रकृत मन्त्रपदय परदुर्महर्षे मन्त्रकृत मन्त्रपदे परद वैश्वदेवी वाजमद्यासगं शिवमनस्था जुष्टा देवेभ्यः शर्म मे यो शर्म पृथिवी शर्म विश्वमिदं जगत् शर्म चन्द्रस्य सूर्यस्य शर्म ब्रह्म प्रजापति भूतं वदिष्ये भुवनं वदिष्ये तेजो वदिष्ये यशो वदिष्ये तपो वदिष्ये ब्रह्म वदिष्ये सत्यं वदिष्ये तस्मात् अहमिदमुपस्तरणमुपस्तृणमुपस्तरणं मे प्रजायै पशूना भूयादुपस्तरणमहं प्रजायै पशूना भूयासं प्राणापानो भृत्वा मा पातं प्राणापानो मामादिष्टं मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमते देवेभ्यो वाचमद्यासगं शुश्रूषेण्या मनुष्येभ्यस्तं मा देव अवन्तु शोभायै पितरो नुमदन्तु ॐ शान्ति शान्ति शान्तिः तच्छयोरावृणीमहे यज्ञाय गातुं यज्ञपतये दैवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भेषजम् नन्नास्तु विपदे चतुष्पदे ॐ शान्ति शान्ति शान्तिः सन्नो वेदः पवतां मातरिश्वासन्नस्तपतु सूर्यः निशं भवन्तु नः जगो रात्रिः प्रतिधीयताम् यच्छतु समादित्य उदेतु नः शिवानः सन्तमा भव सुमृढीका सरस्वती माते व्योमसन्दृशी हृदयैवास्त्वशिवास्तु मध्वास्तु मन्दो भूयास्ममावास्तु चित्स्वज्जवास्तु
प्रतिष्ठस्य भूयात् यस्मात् वेष्टियं च वयं द्वेष्मः वाहि भेषजं विवादवाहि यद्रवः स्वगं हि विश्वभेषजो देवानां दूत ईयते विमौ वातौ वात आसिन्धोरापरावतः दक्षं मे वतु परा न्यवतु यद्रपः तदे गृहे मृतस्य निधिर्हितः ततो न देहि जीवसे ततो न देहि भेषजम् ततो नमः आवहवाद आवातु भेषजम् शम्भोर्मयो भूर्न हृदे प्रण आयोगं शितारिषते इन्द्रस्य गृहसितं त्वा प्रपद्ये सग सास्वः सहयन्मे अस्ति तेन भो प्रपद्ये भुवः प्रपद्ये सुव प्रपद्ये भूर्भुवः सुव प्रपद्ये वायं प्रपद्येन देवतां प्रपद्ये स्मानमघनं प्रपद्ये प्रजापते ब्रह्मकोशं ब्रह्म प्रपद्य ॐ प्रपद्ये अन्तरिक्षं उर्वन्तरं बृहदग्नय पर्वतश्च यय वातस्वस्त्या स्वस्तिमान्तया स्वस्य स्वस्ति मानसानि प्राणपानौ मापतं प्राणपानौ मामाहागिष्टं मयि मेधा मयि प्रजा मयि यज्ञस्तेजो ददातु मयि मेधा मयि प्रजा मयीन्द्र इन्द्रियं ददातु मयि मेधा मयि प्रजा मयि सोयो भ्राजो ददातु यभिरक्तिभिः परिपादमस्मत् नरिष्टेभिरश्विना सौभगेभिः मित्र वरुणो मामहं कामदितिः सिन्धु पृथिवी उदद्योः कयानश्चित्र आभवदूते सदा वृध सखा सचिष्ठया वृता मगं हिष्ठमत्सदन्धसः दृढाचिदारुजे वसो अभीषुणः सखीनामभिता दरिद्रोणा शतं भवाश्रुतिभिः वयस्य पर्णमुपसे दुरिन्द्रं प्रियमेधार्षयो नाथमानाः बद्ध्वान्तमोर्ध्वहि मूर्ध्निजक्षर्मध्यस्मात् निधयेव बद्ध्वा तन्नो देवीरभीष्टय
वीतये शय्यारभिस्रवन्तु नः ईशानवर्याणाम् शयन्निश्चर्षणीनाम् अपोयाचामि भेषज सुमित्र न आप ओषधयस्तन्तर्मित्रस्तस्मै भूयासर्यास्मयन् द्वेष्टियञ्च भयन् द्वेष्मः मोहिष्ठामयो भुवस्थान ओजेदधातना महेरणाय चक्षसे यो वस्विवतमोरस तस्य भाजयते हनः उषतीरिव मातरः तस्मारङ्गनामभो यस्य क्षयाय जिन्वथा जनयथा जनः पृथिवी शान्तासाग्निना शान्तासामि शान्तसुजगं शमयतु अन्तरिक्षयं शान्तं तद्वायुना शान्तं तन्मे शान्तगं सुजगं शमयतु शान्तासादिच्छेन शान्तासामि शान्त सुजगो शमयतु पृथिवी शान्तिरन्तरिक्षगं शान्तिर्द्योयं शान्तिर्दिशः शान्तिरवन्तरदिशः शान्तिरग्निः शान्तिर्वायुः शान्तिरादित्यः शान्तिश्चन्द्रमा शान्तिर्नक्षत्राणि शान्तिरपः शान्तिरोषधयः शान्तिर्वनस्पतयः शान्तिर्गौः शान्तिरजः शान्तिरस्मः शान्तिपुरुषः शान्तिर्ब्रह्म शान्तिर्ब्राह्मणः शान्तिरेव शान्तिः शान्तिर्मे अस्तु शान्तिः अजागो शान्त सर्वशान्त्यामश्यन् विपदे निष्पदे च शान्तिं करोमि शान्तिर्मे अस्तु शान्तिः श्रेश्च ह्रीश्च धृतिश्च मेधा प्रतिष्ठा श्रद्धा सत्यं धर्मस्यैतानिमो तिष्ठन्तमनः तिष्ठन्तु मामागश्रेश्च क्रीश्च धृतिश्च तपमेधा प्रतिष्ठा श्रद्धा सत्यं धर्मश्चैतानि मामाहासिषु वायुषा स्वायुष दोषधीनागं रसेनात् पर्जन्यस्य दष्मेणोदस्थाममृतागम् अनुवत्सक्षर्देवहितं पुरस्तात् शुक्रमुत्सरत् अस्येम शरदः शतं जीवेम शरदः शतं नन्दाम शरदः शतं मोदाम शरदः शतं
भवाम शरद शतको शृणवाम शरद शतं प्रब्रवाम शरद शतमजितास्याम शरद शतं याक्षसो यन्तृषे महतोर्नवात् विभ्राजमानः शरीरस्य मध्यात् समवृषभलोहिताक्षसूर्यो विपश्चित् मनसा पुनातु ब्रह्मण ज्योतन्यसे ब्रह्मण आने ब्रह्मण आवपनमसि धारितेयं पृथिवी ब्रह्मण महेधारितमेनेन महदन्तरिक्षं दिवं दधार पृथिवीगं सदेवा यदहं वेद तदह नारायणि मामेद्वेदोऽधिविस्रसतो मेधामनीषे माविशतगिं समीचीभूतस्य भव्य स्यावरेभ्ये सर्वमायुरयाणि सर्वमायुरयाणि आभिर्गेर्भिर्यदतो नभो नमाप्याय हरिभो वर्धमानः यदा स्तोत्रेभ्यो महिगोत्र रुचसि भुजस्थभाजो अधते ब्रह्म प्रवादिष्मतन्नो आसीत् ॐ शान्ति शान्ति शान्तिः दीक्षां याक्षा क्षमः वर्णस्वरः मात्राबलं सामसन्तानः इत्युक्तस्य क्षाध्यायः सह नौ यशः सहनौ ब्रह्मवर्चसाम् संहिताय उपनिषदं व्याख्यास्यामः पञ्चस्वधिकरणेषु अधिलोकमधिज्योतिषमधिविद्यमधि प्रजमेध्यात्म महासगुंहित इत्याचक्षते अथाधिलोके पृथिवी पूर्वरूपम् योत्तररूपम् आकाशसन्धिः वायुसन्धानम् इत्यधिलोकम् अथाधिज्योतिषम् अग्निः पूर्वरूपम् आदित्यवुत्तररूपम् आपसन्धिः वैद्युतसन्धानम् इत्यधिज्योतिषम् अथाधिविद्यम् आचार्यः पूर्वरूपम् अन्देवास्युत्तररूपम् विद्यासन्धिः प्रवचनगं सन्धानम् इत्यधिविद्याम् अथाधिप्रजम् माता पूर्वरूपम् पितोत्तररूपम् प्रजासन्धिः प्रजननगं सन्धानम् इत्यधिप्रजा अथाध्यात्म
दध्यात्मम् इति मयमः सगृह्णिताः य एवमेतामहासगुंहिता व्याख्याता भेदा सन्धीयते प्रजया पशुभिः ब्रह्मवर्चसेना नाद्येन सुवर्गेण लोकेन यच्छन्दसे वृषभो विश्वरूपः छन्दोभ्योऽध्यमृता संबभूव समेन्द्रो मेधया स्पृणोतु अमृतस्य देवधारण भूयासां शरीरं मे विदर्शनम् एक्वा मे मधुमत्तमा कर्णाभ्यां भूरिविश्रुवै ब्रह्मणघोषोऽसि मेधया पीतः श्रुतं मे गोपाय आवहं देवि तन्वाना पूर्वाणादिरमात्मनः दासागुंसि मम गावश्च अन्नपाने च सर्वदा ततो मे सृजमावह लोमसं पशुभिः सह स्वाहा आमायन्तु ब्रह्मचारिण स्वाहा जने सनि स्वाहा त्रयानुवस्य सोऽसाने स्वाहा प्रविधानि स्वाहा समाभगप्रविश स्वाहा तस्मिन् सहस्र साखे भगान्वयमृजे स्वाहा यथा प्रवर्तयन्ति तथा मासाः नरा एवं मां ब्रह्मचारिणः धातरायन्तु सर्वदा स्वाहा प्रतिवेशोऽसि प्रमाभाहि प्रमापद्यस्व ऊर्भुवस्सु भरिति वा एतास्तिस्रो व्याहृदयः वासमहस्मैताञ्च तद्धि महाजमस्य प्रवेशयते महनिति तद्ब्रह्मा आत्मा अङ्गान्य एवताः भूरिति वा अयं लोकः भयित्यन्तरिक्षं शिवरेत्यसौ लोकः भयित्यादित्यः आदित्येन वैव सर्वे लोकमहीयन्ते भूरिदिवा अग्निः भव इति वायुः भरित्यादित्यः मह इति चन्द्रमाः चन्द्रमसा वाव सर्वाणि ज्योतिर्गुंषिमहि यन्ते भूरिति सामानि शिवरिति यजुगंसि महायते ब्रह्मा ब्रह्मणा वैव सर्वे वेदमहीयन्ते भूरिति वै प्राणः भव इत्यपानः भरिति व्यानः मह इत्यन्नम् अन्नेन वाव सर्वे प्राणमहीयन्ते एतश्च
चतस्रश्चतुर्था चतस्रश्चतस्रो व्याहृदयः तायो वेद वेद ब्रह्मा सर्वेस्मै देव बलिमावहन्ति हृदय आकाशः तस्मिन्नयं पुरुषो मनोमयः अमृतो हिरण्मयः अमृतेन तालुके स्तन इव लम्बते इन्द्रयोनिः यत्रासौ केशा को विवर्तते शीर्षकपाले भूरित्यग्नौ प्रतिष्ठति भुव इति वायो परित्यादित्ये मह इति ब्रह्मणि आप्नोति स्वराज्यम् आप्नोति मनसस्पतिम् वाक्पतिश्चक्षुष्पतिः श्रोत्रपतिर्विज्ञानपतिः तत्ततो भवति आकाशशरीरं ब्रह्मा सच्चात्मप्राणाराम अनानन्दम् शान्ति समृद्धममृतम् इति प्राचीनयो यो भास्वा पृथिव्यन्तरिक्षं द्यो दिशोऽन्तरदिशो अग्निर्वायुरादित्यश्चन्द्रमा नक्षत्राणि आप ओषधयो वनस्पतय आकाश आत्मा इत्यादिभूता अध्यात्मम् प्राणो व्यानो पानौ नः समानः चक्षुश्रोत्रं मनोवक्त्वके कर्ममागो कृष्णावास्ति मज्जा एतदधिविधाय ऋषिरवोचत् शान्तं वा इदगो सर्वम् पाण्डेनैव पाण्डज्ञ स्पृणोतीति ओमिति ब्रह्मा ओमितीदगं सर्वम् ओमित्येतदनुकृति अस्मवान् श्रावयन्ति ओमिति सामानि गायन्ति ओगो सोमिति शस्त्राणि संसन्ति ओमित्यध्वर्य प्रतिगरं प्रतिगृह्णाति ओमिति ब्रह्मा प्रसौति ओमित्यग्निहोत्रमनुजानाति ओमिति ब्राह्मण प्रभक्षन्नः ब्रह्मोपाप्नवानीति ब्रह्मैवोपाप्नोति च स्वाध्याय प्रवचने च सत्यं च स्वाध्याय प्रवचने च तपश्च स्वाध्याय प्रवचने च तमश्च स्वाध्याय प्रवचने च तमश्च स्वाध्याय प्रवचने च अग्नयश्च स्वाध्याय प्रवचने च अग्निर्वायुरादित्य
अग्निहोत्रं च स्वाध्याय प्रवचने च अतिथयश्च स्वाध्याय प्रवचने च मानुषं च स्वाध्याय प्रवचने च स्वाध्याय प्रवचने च जनश्च स्वाध्याय प्रवचने च प्रजादिश्च स्वाध्याय प्रवचने च सत्यमिति सत्यवचार हेतरः तप इति तपनित्य पौरुषिष्टिः स्वाध्याय प्रवचने एवेति नागमो कल्याः तद्धितपस्तद्धितपः మేడం పెట్టుకోండి